नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं वायुकामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्ष गजवक्त्रं चतुर्थकं लंबोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तं विघ्नराजेन्द्रं ध्रुवणवर्णं तताष्टकं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्देहपटेन्नर न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासेत् फलं लभे संवत्सरेण सिद्धिं च लभते न संशयम् अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पये तस्य विद्या भवेत् सर्वा श्रीगणेशस्य प्रसादिति इति श्रीनारदपुराणे सङ्कटनाशन श्रीगणेशस्तोत्रसम्पूर्णम्।